विश्वं दर्पणदृश्यमाननगरीतुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये। स्वात्मानमे वाद्वयं यः साक्षात् कृते प्रबोध समये। स्वात्मानमे वाद्वयं तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये। बीजास्यान्तरिवान्कुरो जगदिदं प्राज्ञर्विकल्पं पुनर्माया कल्पित देशकालकलनावैचित्र्य चित्रीकृतम्। मायावीव विजृम्भयत्यपि महायोगीव यस्वेच्छया तस्मै श्री गुरुमूर्तये नम। इदं श्री दक्षिणामूर्तये। यस्यैव।